हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. श्रीमन्नारायणीयं दशकं 31. प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्न जितरचयन् अञ्जलिं सञ्जगाद. मक्तः किं ते समभिलषितं विप्रसूनो वद त्वं विक्तं भक्तं भवनमवनीं वापि सर्वप्रदास्ये. तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन्. भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीतु तु निगदिते कस्य हास्यं न वा स्यात्. विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनीत्यालपक्तां सदृप्यन्. यस्माद्दर्पा त्रिपदपरिपूर्त्यक्षमः क्षेपवादान् बन्धं चासावगमत् अत दर्होऽपि गाढोपशान्त्यै. पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथतोऽयं. दैत्याचर्यस्तव खलु परीक्षार्थिनः प्रेरणाक्तं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे. याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः. विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयक्तोऽयपूर्वम्. निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुः ऋषयः सामराः पुष्पवर्षम्. दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदधवधीकृत्य विश्वाण्डभाण्डम्. त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान्. हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली. तावद्दैत्यात् स्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन्. कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः. पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि. पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीक्त्वाम्. दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. मत्सायुज्यं भज च पुनरित्यन्वगृह्णाबलिं तं विप्रैः सन्तानित्यमखवरः पाहि वातालयेश.